हरिः ओस्तुधिं यदि पतिप्रसादिनीं प्याजहारयति राजविंशतिं तं प्रभन्नधनषादहाम्बुधम् औमिसौम्यवरयो हिपुङ्गमम् श्रीमाधवाङ्ग्रुजलजत्वय नित्यसेवा प्रेमाविलाजय पराङ्जपादभक्तम् कामादिदोषकरमात्मपदाश्रुदानां कामानुजं यदि पदिं प्रणमामि मूर्ध्ना श्रीमादभाङ्ग्रिजलचत्रय नित्यसेवा प्रेमाविलासय पराङ्गुसपादभक्तं कामानुजं यदि पदिं प्रणमामि मूर्ध्ना तिरंग गराज धरणां पुजराजं हंसं श्रीमत् परां गुजपदां गुजृंगराजं श्री भक्तनाद परहाल मुहाज्य मित्रं शिवच्च सिन्न शरणं यदि राजमिढे वाधाज्यतेन्द्र मनसा बबुशाच यस्मते पाधा रविन्दय अवलंब पदधाम गुरुणां धानुचिन्दनपरः सदथं भवेयम् नित्यं यदीन्द्रदु स्मृधौ मे शक्तं मणो बभुधवाग्गुणकीर्तनेशौ कृत्यञ्च दास्य करणं <laughs> तु <laughs> करत्वयस्य <laughs> पृध्यन्तरेस्तु <laughs> विमुखं <laughs> करणत्रयम् च अष्टाक्षराज्ञमणुराजपदत्रयार्थ निष्ठां ममादरविदरात्य यदीन्द्रनादः शिष्ठाग्रगण्यझनसेव्य भवत्पदाब्जे पृष्ठास्तु नित्यमनुभूय ममांश्च बुद्धिः अल्पाभिमेन भवदीयपदाब् च भक्तिः सब्धा तदेहा गरुषिरन्वहमेतदेहा मद्भाभवे तत्त्वारहार्य यदिराचितयैक सन्तो वृद्ध्या बुसुर्नरबुस्त्वहमीतृजोऽपि श्रुध्यादिशिद्धनिकिलात्मगुणाश्रयोऽयम् इत्याधरेण कृदिनोऽपि मिद प्रवुक्तम् अध्यापिभञ्जनपरोऽत्र यदीन्द्रवर्ते दुःखाबोघम् अणिजं दवजुष्टज्येष्टः सब्धादिबोघनिरदः शरणागदाख्ययः त्वत्पादभक्त इवशिष्टजनौ गमध्ये निध्याचरामि यदि राजततोऽस्मि मूर्गः नित्यम् त्वहं परिभवामि गुरुम् च तत्ते वधामपि न किञ्चिदहोऽपिभेमि इत्थम् षडोऽप्य षडवत् पृष्टश्चरामि यदि राजदतोऽस्मि मूर्घः हा हन्त हन्तमनसा क्रियया च वाचा योगं चरामि सददं त्रिविधा अपचारान् सोऽहं तवा प्रियकरप्रियकृत्वदेव कालं नयामि यदि राजदतोऽस्मि मूर्घः कृधे यदि भवन्त्यभयानुधावलज्जा पुनःकरणमस्य कथं कडेत् मोहेन मेन भवदीयभयाधिरेशः तस्मात् पुनः पुनरघं यदि राजगुर्वे अन्धर्बहिषसगलवस्तुषु सन्दमीशम् अन्धः गन्धर्भवस्य हृदयः भवामि अन्धत्वदग्रगमणस्य यदीन्द्रनार्हः ताभत्र ही जनिदुःखनिभातिनोऽपि देहस्तिधौ मम रुचिस्तनन्निवृद्धौ एतस्य कारणमहोपापमेव नाधत्वमेव हरत यदि राजशीघ्रं एषोऽहमेव नः पुनर्जहदीदृशस्तत् रामानुचार्यकरुणै वधुमत्कधिस्ते शुद्धात्मया मुणगुरुत्तमपूरणाद पट्वाक्यदेशिगवरोक्तसमस्तनैष्यम् अध्याससङ्कुसिदमेवमयीघलोके तस्मात्यतीन्द्रकरुणै वधुमत्कधिस्ते शब्दादिबोघविषया ऋषिरस्मधीया नष्टा भवद्विह भवद्यह्या यधीन्त्रः दद्दासदासगणनाचरमावदौ यः दद्दासदैकरसदाविरथा ममास्तु शुद्ध्यग्रवेद्य निजदिव्यगुणस्वरूपः प्रत्यक्षधामुदघस्विह पश्य स धापवदिधे यदि राजदस्मात् सप्त स्वकीयजनपापविमोचने कालत्रये कालत्रयेऽपि करणत्रयनिर्मिधादि पापक्रियैष शरणं भगवत् शमैव सासस्त्वयैककमलारमणेऽर्तिता यद् क्षेमस्य एव हि यदीन्द्र श्रीमन्यदीन्द्रदबिह्वपदाब् च सेवाम् शीशैलनादकरुणापरिणाम दत्ताम् तामन्महम् मम विवर्तयनादश्याघा कामम् वृत्तमखिलम् च निवर्तयत्वम् विज्ञापनम् यदिदमत्यदुमामकीनम् अङ्गीकुरुष्व यदि राजदयाम्बुराशे अघ्नोऽयमात्मगुणले यस्मात्तनन्यशरणो भवधीति मत्वा विज्ञापनम् यदिदमत्यजु मामकीनम् अङ्गीकुरुष्व यतिराजदयाम्बुराजे अज्ञोऽयमात्मगुणले स विवर्तितश्च तस्मात्तनन्यशरणो भवधीति मत्वा हरि